इदं ब्रह्म पुनीमहे वैश्वदेवी प्रणति देव्यागातो यस्यै पप्पे स्तनवो वीतपृष्ठाः तया वदन्तस्य धमाद्येषु वयग्स्यामपतयोर्हीणां वैश्वानरोरश्मिभिर्मा पुनातो वात प्राणेने शरोमजोभूः द्यावा पृथिवी पयसापयोभिः ऋतावरे यज्ञये मा पुनीतां बृहद्भिः सवितस्तुभिः वरसिष्ठैर्देवमन्मभिः अग्ने दक्षये पुनाहिमायन देवा पुनता एनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानिरध्येति ऋषिभिः संहृतगण्डसं सर्वगं सपूतमस्नाति स्वधितं मातरिस्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगण्डसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधोदकं पावमाने स्वस्त्येनेः सुदुगाहि पयस्वतीः ऋषिभिः संहृतोरतः ब्राह्मणे मृदकं हितं पावमानेर्दिशन्तनः इमं लोकमधो अमुकामान् समर्थयन्तनः देवीर्देवैः समावृताः पावमाने स्वस्त्यनेः सुदुघाहि घृतश्चितः ऋषिभिः संहृतोरतः ब्राह्मणे मृदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यप्रणन्तु मा प्राजापत्यं पवित्रम् शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्य नीति सह मा पुनातु सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रवृणाभिपुनातु मा जातवेदा मूर्त्यन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाया गातुं जिज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुडेभ्यः ऊर्ध्वञ्जिगादभिर्जं जन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः भवन्तु पीतजे सिञ्जोरभिस्रावन्तु नः ॐ अन्ताकाय मृत्युवे नमः प्राणापानाय ते रमन्तां यहायमस्तु पुरुषः सहासो नासोर्यस्य भागे अमृतस्य लोके उदेनं भगो अग्रभीदुदेनं सोमो अंशुमान् उदेनं मरुतो देवावन्द्राग्ने स्वस्तजे इहते सूर्यः प्राणयः यो रहते मनाः उत्पानिरुच्याः पादेभ्यो देव्या वाचा भारामसि पुत्रा मातः पुरुषमावापत्था मृत्यो पट्वी समवमुञ्चमानः माच्छित्था अस्मालोकादग्ने सूर्यस्य सन्दृशाः तुभ्यं वातपवतां मातरिस्तादुभ्यं वर्षन्तु मृतान्यापाः सूर्यस्ते चिन्तापादित्वां मृत्युर्दायताम् मा प्रमेस्थाः ज्ञानन्ते पुरुषणावयानं जीवादन्ते दक्षातादिं कृणोमि आहिरो हे मम मृतं सुखं रथमधजर्विदधमावादासि माते मनस्तत्र गान्मातरो भून्मा जीवेभ्य प्रमादो मानोगा पितरोरं विश्वे देवाभिरक्षन्तु त्वयः मा गता नामादिधायेरिन्द्रपरावतम् आरोहतमासो ज्योतिरेख्याते हस्तोरभामहे श्यामश्च त्वामासबलश्च प्रेरितो यमश्च जोपाधिरक्षी स्वानौ अर्वाङ्गे हिमाविदीध्यो मात्राधिष्ठः पराङ्मनाः मैतं बन्धामोगाधूमेन पूर्वं नेथतं ब्रावीमि तमा एतत्पुरुषमा प्रपद्धा भयं परस्तादभायन्ते अर्वाक् रक्षन्तु त्वाग्नयोजे अप्स्वाहन्ता रक्षातु त्वां मनुष्यायमिन्धते वैश्वानरो रक्षो जहतवे विद्युता सह मात्वा क्रव्यादभिमं सारात् सङ्गासकाच्चरं रक्षातत्वाद्यो रक्षात पृथिवीजोर्यश्च त्वा रक्षातां चन्द्रमाश्च अन्तरिक्षं रक्षतु देवहेत्याः बोधश्च त्वा प्रतिबोधश्च रक्षतामस्वप्नश्च त्वा नवद्राणश्च रक्षतां गोपायंश्च त्वा जागरणश्च रक्षतां
ते त्वा रक्षन्तु ते त्वा गोपायन्तु तेभ्यो नमस्तेभ्यः स्वाहा जीवेभ्यस्त्वा समुद्रे वायुरिन्द्रो धातु सवितां त्रायामाणः जीवेभ्यस्त्वा समुद्रे वायुरिन्द्रो धातु सविता त्रायामाणः मा त्वा प्राणो बलं हासीत सुम्तेन पयामसि मा त्वा जम्भः संहानर्मातमो विदन्मा जिह्वा बर्हिः प्रा मयुः कथा स्याः उत्वा आदित्यावसावो भरन्तु इन्द्राग्ने स्वस्तजे इह तेजोरिह प्राण इह योरहते मनाः उत्वा निरुणत्यापादेभ्यो दैव्या आभाजा भारामसि उत्क्राम उत्वा मृत्योरोटाधे सोमाराग्निरपि परन् अयं ते एव इहैवास्त्वयं मामुत्रागाजतः इमं सहस्रावीर्येण मृत्योरुत्वा आरयामसि उत्वा मृत्योरापि परं सन्धामन्तु उत्वा मृत्योरापि परं सन्धामन्तु वयोधसाः मात्वा व्यस्तकेस्योः मात्वा घरुदोरदन् आह आर्षमवेदं वा पुनराघा पुनर्नवः सर्वाङ्गसर्वन्ते चक्षुः सर्वमायुष्ठिते विदं व्यावात्ते ज्योतिर्भूतपत्तमो अक्रमेत् अपत्वन् नृत्यं निररोधमुपयक्ष्पुण्डितध्वसीम् आराभस्वे मामृतस्य सृष्टिमच्छिद्यमाना जनदश्चिरस्तु ते असन्त आशु पुनराभारामोपाघा मा प्रमेस्थाः श्रीपातान् ज्योतिरभ्ये सर्वाङ्गात्वा आहरामि शतशा आरदायाम् अपमञ्चन् मृत्युपासानसस्तिन्द्राखीय आयुप्रतरं ते दधामि वातात्ते प्राणमाविदं सूर्याच्चक्षुरहन्तवं यस्ते मनेतुद्धा आरयामि संवित्स्वाङ्गैर्वदा जिह्वयालापन्ने प्राणेन त्वाद्विपदां चतुष्पदामग्निमेव जातमभिसन्धामामि नमस्ते मृत्योचक्षुषे नमः प्राणायाते करम् अयं जीव तुमामृतेवं समीरयामसि ऋणाम्यस्ये भेषजं मृत्यो मा पुरुषं वधीः जीवलान्नाघारिणां जीवन्ते मोटाधीमहं त्रायमाणां सहामनां सहस्वतीभिः वेस्मा आरिष्टता आदये अधिब्रूहि मारावधा सृजेवं तवैव सन् सर्वाहाया इहास्तु भवा सर्वो मृणतं शर्मा यच्छतमपसिद्ध्यादिरितं धत्तमायोः अस्मै मृत्यो अधिब्रूहि मन्दायस्वोदितो होयमेत् अरिष्टः सर्वाङ्गसुसृज्जरसा सितः आयन आत्मना भुजामश्नुतां देवानां हेतिः परित्वा वृणक्तु पारयामि त्वारजासा उत्वा मृत्योरापि परम् आराधग्निं कव्यादं निरोहं जीवाता वेते परिधिं दधामि यत्ते नियानं दशं मृत्यो अनवधर्ष्यं पाथ इमं तस्मात् द्रक्षन्तो ब्रह्मा अस्मै वर्मा गृह्णसि ऋणामेते प्राणापानो जनां मृत्युं दीर्घमायुस्वस्ति वैवस्वतेन प्रहेतान्यवदूतां तरतोपासेधामि सर्वान् आराधरातन्निररोतिं परोग्राहिं कव्यादः पिशाचान् रक्षो यत्सर्वं दुर्भूतं तत्तमा इवापाहन्मसि अग्नेस्ते प्राणमृतादायुष्मतो वन्वे जातवे एतसः अधानरिष्या अमृतस्तजोरसस्तत्ते गृणामि तदु ते समृद्धतां स्वेते स्तां जावा पृथिवी आसन्तापे आभिश्रियो सन्ते सूर्य आतापतु संवातो वादते हृदि शिवा अभिक्षारं तत्त्वापो दिव्यापयस्वतीः शिवास्ते सन्तोषाधय उत्वा आहारमधारश्चाप्तारां पृथिवीमभि तत्र त्वाच्चो रक्षतां सूर्याचन्द्रमसा बुभा यत्तेवासपरिधानं जान्निविङ्गृह्णुषे त्वं शिवन्ते एतन्वे एतत्कृण्मस्सं स्पर्शे दूक्ष्णमस्तु ते यत्क्षरेण मर्तया तासु तेजसा वप्तावपासके सस्मश्रु शुभं मुखं मान आयुप्रमोषीः शिवो ते एस्तां व्रीहि यवावा बलासा वादो मधु एतो यक्षं विबाधेते एतो मुञ्चतो अम्हासः यदस्नासि यत्पिबासि धान्यं कृष्याः पयाः यदाद्याहं यदा नाद्यं दर्वन्ते अन्नामविडिङ्गृह्णोमि अह्ने चत्वारात्राये शोभाभ्यां परे दद्मति अराजेभ्यो जिघत्सुभ्या इमं मे परिरक्षतां
सुतन्ते युतं हायनान् द्वे युगे त्रीणि चत्वारि कृण्मः इन्द्राग्ने विश्वे देवास्तेनो मन्यन्तां मह्रोणीयमानाः शरदे त्वा हेमन्ताय वसन्ताय ग्रीष्माय परे दद्मते वर्षाणि तुभ्यं श्वानान् एषवर्धन्त ओषाधीः मृत्युरे एषे द्विपदां मृत्युरे एषे चतुष्पदां तस्मात् त्वां मृत्योर्गोपाते रुद्भारामि समाबिभेः सोरिश्चनमारिष्यसि माबिभेः न वै तत्र म्रियन्ते नो यञ्च धमन्तमाहं सर्वो वै तत्र जीवति गौरस्वः पुरुषः पशुः यत्रेदं ब्रह्म क्रियते परिधिर्जीवनायकं परित्वा पादसमानेभ्योऽभिचारात् सबन्धुभ्यः अमृर्भवामृतोऽति जीवो मातेहा शिशुरस वस्यरीरं ये मृत्युव एकाशतं जानाष्ट्रादितार्याः मुञ्चन्तु तस्मात् त्वां देव अग्नेर्वै स्वानरा दधि अग्नेश्चरेरमतिपारयिष्णो रक्षोहाति सपत्नः अधो अमीव चादानः पूतुर्दुर्नामा भेषजम् रक्षोहणं वाजिनमाजिघर्मे मित्रं रधिष्ठमुपायामि शर्मा सिदा आनो अग्निकृतभिस्तमिद्धस्तनो दिवादरिडप्पातनक्तम् अयोदं स्ट्रो अर्चिता आयातधानानुपस्पृशजातवेदस्तमिद्धः आजिह्वया मूरा देवान् दवस्तक्रव्यादो पृष्ट्वापि धत्श्वासन् उभो भाया विन्नुपाधेहिदं स्ट्रो तस्य जानो वारं परञ्च उदान्तरिक्षे परे याच्यग्नेयं भैस्तन्धे एकभयातधानान् अग्ने तुजं जातुधानस्य भिन्दी हिंस्रास्य निरहरासाहत्वेनं हरासाहन्त्वेनं प्रपर्वाणि जातवेदस्तृणेः द्रव्यात्वा विष्णुर्विजयनोत्वेनं एत्रेदानीं पश्याश जातवेदस्तिष्ठं तमग्न उत वाचरन्तम् उदान्तरिक्षे पतन्तं जातधानं तमस्ता विद्यतर्भातिदानः यज्ञेर्जो सन्नमानो अग्ने वाचासल्याौ अशनीभिर्दिहानः ताभिर्विद्यहृदाये जातधानान् प्रतीचो बाहून् प्रतिभङ्घेताम् उतारब्धाञ्जलिः जातवेद उतारे बाणां नृत्यभिर्जातधानान् अग्ने पूर्वो निजाहिसोऽसो जान आमादः श्विङ्कास्तमादन्तेन एहिं इह प्रब्रूह्यतमस्तो अग्नेयात् इह प्रब्रूह्यतमस्तो अग्नेयात् तथा नो यदं कृणोति तमाराभस्तु समिधा आयविस्तृचक्षाश्चक्षुषेरन्धयेन तीक्ष्णेन आग्ने चक्षुषारक्षयज्ञं प्राञ्चं वसुभ्यः प्रणाय प्रचेतः शिंसं रक्षां सविसोऽसो जानं मात्वा आदभञ्जातधानान् रजक्षारक्षपरेवस्य वीक्षदस्य त्रीणि प्रतिशृणैश्चग्राः तृणम्बसा आना सुमना सस्तुमधास्मभ्यं सह वीरन्दैन्दाः इंसुं दक्षां सविसोऽसो जानं मात्वा आदभञ्जातधानान् रजक्षः इंसुं दक्षां सविसोऽसो जानं मात्वा आदभञ्जातधानान् नृचक्षः नृचक्षारक्षपरेपस्य वीक्षदस्य त्रीणि प्रतिशृणैश्चग्राः तृणम्बसा आना सुमना त्रियादधानप्रसीदन्त एतुल्योऽग्ने अनुतेन हन्ति तमक्षिषा स्फूर्जयन् जातवेदस्तमक्षमेणं गृह्णतेन युङ्घी यदग्ने अद्य मिथुनसपातो यद्वाचः सृष्टं जनेन्दरेभाः मन्योर्मनासस्तरव्याः यातया आवृत्यहृदाय यातधानान् परा स्नेहितपादा यातधानान् परा आग्ने रक्षोहराजातृणेः परार्चिता मूरा देवान् तृणेः परा चतुर्भस्सोऽसो चतुस्तृणेः पराज्यदेवावृजनं श्रोणन्तु प्रत्यगेनं सपथा आयन्तु सृष्टाः वाचास्तेनं दरावृच्छन्मन्मन् विश्वस्येतु प्रसीतं जातुधानाः यः पौरोषेयेण क्रविटा समङ्क्तेयो अश्वेन पशुना जातुधानाः यो अग्न्यायाभरादिक्षीरमग्ने तेषां शेरर्षाणि हरसापि वृश्च विषङ्गवां जातुधाना भरन्तामावृश्यन्तामदीतये दुरेवाः परेणां देवस्साविता दातु परा भागमूटाधीनां जयन्तां संवत्सरेणं वज उश्रियाय
तस्य मासे जातधानो नृजक्षः ऋजक्षारक्षपरे द्विजोषामग्नेय तमस्सान्तं प्रत्यञ्च मर्चिता विद्यमर्माणि सनादग्ने मृणतया तथा नान्नत्वा रक्षांसि कृतानासुदिग्युः सहमोरार्णोदः द्रव्यादो माते हेत्यां रक्षता दैव्यायाः तन्नो अग्ने अधरादो दग्धस्तुं पश्चात् रक्षा पुरस्तात् प्रदित्येते अजराजस्तभिष्ठा अघसंसं सोऽशोचितो दहन्तु पश्चात् परस्तात् दरादुतोत्तरात् कविकाव्येन परिपाक्यग्ने सखा सखा आयमजरोजरिम्णे अग्ने मर्ताम् अमर्त्यस्त्वन्नाहं तदग्ने चक्षुप्रतिधेहि रेभेता भारजो येन पश्यासि यातधानान् अधर्वपज्योते दैव्येन सत्यं धूर्वन्तमचितन्योडां परित्वाग्ने परं वयं विप्रं सहस्य धीमहि निषद्वर्णं दिवे देवे हन्तारं भङ्गुरावादः विषेण भङ्गुरावादप्रतिस्म रक्षसो जहि अग्ने तिग्मेन शोषिता तपोरग्राभिरर्चिभिः विद्योतेना बृहता भातिग्निराविर्विश्वानि कृणुते महित्वा प्रादे एवेर्माया साहदे दुरे भास्ते एते शृङ्गे रक्षोभ्यो विनिक्ष्वे एते शृङ्गे अजरे जातवेदस्तिग्महे एते ब्रह्मा संसिते ताभ्यां दुरहार्दमभिदासन्तं किमेदिनं प्रत्यञ्जामर्चिषा जातवेदो विनिक्ष्वा अग्निरक्षां सुसेधति शुक्रसो चिरमर्चः सुजिह्पावक ईड्याः इन्द्रासो मातपा तन्नक्षा अब्जुतन्यर्पयितं वृषणातमो वृथाः पराश्रीतमजितोऽन्योटतं हतन्नुते धाम्नसेसीतमत्रिणाः इन्द्रासो मसमखसं समभ्या आखिन्तपर्यस्तु चरुरग्निमा इव ब्रह्मद्विते क्रव्याते घोरचक्षुते त्वेदो सत्तमनभाजिङ्के मीदने इन्द्रासो मा दुष्कृतो भव्रे अन्तरानारम्भणे तमासि प्रविध्यतं यतो नैतां पुनरेकश्च नोदयत्तद्वामस्तुतः सेवन्नुमच्छावाहम् इन्द्रासो मा वर्तजातं दिवो वधं तं पृथिव्या अघसं सायतर्हाणम् उत्तक्षतं स्वर्याहं पर्वतेभ्यो येन रक्षो वावृधारण्यजोर्बाधा इन्द्रासो मा वर्तजातं दिवो वसन्तं पृथिव्या अघसं सायतर्हाणम् इन्द्रासो मा वर्तजातं दिवस्परयज्ञतप्तेभिर्यममस्माहन्मुखिः तवर्णपथेभिरजरेभिरत्रिणो निपर्षाने विद्युतं जन्तूस्वरम् इन्द्रासो मा परेवां भूतु विश्वता इयं मतिकक्ष्या स्वे एव भाजिनाम् यां वां होत्रां परिहिनोमि मेधयेमां ब्रह्माणि नृपति इव जिन्वतं प्रतिस्मरेधां तुजिजिद्भिरेवैर्हतन्द्रो रक्षसो भङ्गुरवादः इन्द्रासो मा दुष्कृते मा सुखं भूत्यो मा कदाचिदभिदातादिद्रुः यो मा पाके नमना चाचरं तमभिचष्टे अनुतेभिर्वचोभिः आपायव काचना सङ्गृभीता असन्नस्त्वा सात इन्द्रभक्ता एपाकसंसंविहरं त एवैर्येव भद्रं दूषयन्ति स्वधाभिः अहाजे भातान् प्रददात सोम आवादधात निररोतेरुपस्थे यो नरसन्दिप्सादि विद्वा अग्ने अश्वानाङ्गवां दस्तनूनां रिपुस्तेनस्ते जगृदभ्रमे दुर्डहीयतां तन्वाः तनाच परस्सो अस्तु तन्वाः तनाच तिस्रा पृथिवीरथो अस्तु विश्वाः प्रतिष्ठितेसो अस्य ते पादयो मादिपादप्सादयस्य नक्तं सविज्ञानं चेकिदृशे जनाय सच्चा सत्यवचासे पस्पृधाते तयोर्यत् सत्यं जाधरद्रुजे यस्तदित्सोमो प्रतिहन्त्यासाते अवावतमो आवृजनं हीनोदनक्षत्रियं विधया धारयन्तं हन्त्यरक्षो हन्त्या सद्वदन्तमुभाविन्दस्य प्रसीतौ सजाते यदि वाहमनो तदेवो अस्तु मोघं वा देवां अप्यूहे अग्ने किमस्मभ्यं जातवेदो हृणीटे द्रोघवाचस्ते निररथं सा चिन्ताम् अद्यामूनि यदि तथा नो अस्मीति वायुस्ततपपूरुषस्य अथा सवीरैर्दशभिर्विजो यायो मामोघं जातु धानेत्याह यो मायातं जातु धानेत्याह यो वा रक्षास्वेरस्मेत्याह इन्द्रस्तं हन्तु महतावधेन विश्वस्य जन्तोराधमस्मादेश्च
प्रजाजगाति खर्गले एव नक्तमपद्रुस्तन्वाहं गुहामनं वव्रमाणतमवसापादे जग्रावानोऽग्निन्तरक्षसाम् उपब्दैः विदिष्टद्धम्मरतो विक्ष्वेः क्षता गुरुभायता रक्षसस्तम्भे नष्टन वयोये भूत्वा पदयन्ति नक्तभिर्ये पारिपोदधिरे देवे अध्वरे प्रवर्तय दिवोत्मानमिन्द्रसोमासदं मघृवन् संसे साथी प्राक्तो अपाक्तो अधरादो दक्तो गोभिजाहि रक्षस पर्वातेन एतवुच्चे पादयन्ति स्वजातव इन्द्रं दिप्सन्ति दिप्सबोधाभ्यं तदे एते शक्रपितोनेभ्यो वदन्नूनं द्रुजदशनं जातु मध्याः इन्द्रो जातु नामा भवत्पराजरोः विर्मथीन मभ्याः विवासताम् अभीतु शक्रपारसुर्यधावनं पात्रे एव भिन्दन् सतये एतु रक्षसाः उलूकयातं सुलोकायातं जहिस्वजातमुदकोकायातं सुवर्णयातमुदगृध्रायातं दृढदे एव प्रमृण्ण रक्षा इन्द्र मानो रक्षो अभिलज्ञातु मा वदपो ओच्छन्तु मिथुना एके मेदिनाः पृथिवीर पार्थिवात् पात्तुं हासोऽन्तरिक्षं दिव्यात्मा तस्मान् इन्द्राजहिपुमान् सुञ्जातु धानामुतस्त्रियं मायया सादानं विग्रे एव सोमूरा देवार्जन्तु माते द्रोजक्षविजक्ष्मेन्द्रश्च सोमजागृतं रक्षोभ्यो वधमस्य तमसनिं यातु मध्याः अयं प्रातिसरो मणिर्वीरो वीराया बध्यते वीर्यावान् सपत्नः सूरा वीरपरिपाणः सुमङ्गलाः अयं मणिस्सापत्नः सवीरसहस्वान् वाचेतः मान उग्रः प्रत्यकृत्या दोषयन्नेति वीरः अनेनेन्द्रो मणिना वृत्रमाहन्नेनासूरान् परा भावयन्मनेति अनेन आजेद्यावा पृथिवी उभे इमे अनेन आजेद् प्रतिशश्चतस्रः अयं साक्ष्यो मणिप्रादे वर्तप्रातिसरः ओजस्वान्मृधवदेतो अस्मान् पाद् सर्वताः तदग्निरा आह तदतोम आह बृहस्पतिस्तविता तदिन्द्राः ते मे ए देवा पुरोहिता प्रदेजे कृत्या प्राति सरैराजन्तु ते मे ए देवा पुरोहिता प्रदेजे कृत्या प्राति सरैराजन्तु ये श्राक्तिं मणिञ्जन अवर्माणि कृण्वते एते सदा सदायतो यज्ञं देवेषु यच्छतः अतन्साम इदप्राक्षं हविरोजो यजुर्बलम् ये श्राक्तिं मणिञ्जन अवर्माणि कृण्वते एते सदा सदायतो यज्ञं देवेषु यच्छतः ये श्राक्तिं मणिञ्जन अवर्माणि कृण्वते सूर्या इव दिवा मारुष्य विकृत्या बाधदेवसे श्राक्तेन मणिर्षेणेव मनीषिणा अदे एतं दर्वा अप्रदानामृधो हन्मि रक्षसाः या कृत्या आङ्गिरसेरया कृत्या स्वयंकृता यावोचान्येभिः प्राभूताः उभयेस्ता परावन्तु परावतो न भातिं नाव्याहते अस्मै मणिं वर्मा पच्छन्तु देवा इन्द्रो विष्णुस्तविता रुद्रो अग्निः प्रजापादिः परमेष्ठे विराण्वै स्वानररितायश्च सर्वे उत्तमो अस्योटाधीनामनड्वाण्डिकादामिव व्याघ्रस्वपादामिव यमैक्षामावीदामतं प्रातस्पशानमन्तीदं सेद्व्याघ्रो भावत्यथो सिंहो अथो वृषा अथो असपत्तकर्षा नो यो बिभर्ति मां मणिं नैनं झञ्झप्सरसो न गन्धर्वानमर्चाः सर्वासो विराजति यो बिभर्तीवं मणिं कस्य पस्त्वामादृत कस्य पस्त्वा समयेरेत् अभिभस्मेन्द्रो मानुषे बिभ्रत्सं श्रेष्ठिणेजेत् मणिं सहस्रावेरिं वर्मा देवा कृणुतं स्वादीक्षाभिर्यज्ञेर्यस्वादिघां सदे प्रत्यक्तमेन्द्रतञ्जाहि वज्रेण सुतपर्वणम् अयमित्वे प्रादे वर्त ओजस्वान् सञ्जयो मणिः प्रजान्धरञ्जरक्षतु प्रेपाणस्सु मङ्गलाः असपत्तन्नो धरादासपत्तन्न उत्तरात् इन्द्रादपत्तन्न पश्चात् ज्योतिस्सूरपुरस्कृतिः वर्मा मेद्या वा पृथिवी वर्मा हरवर्म सूर्याः
वर्मा म इन्द्रश्चाग्निश्च वर्मा धाता धातु ते ऐन्द्राग्निं वर्मा बहुलं निदुग्रं विश्वे देवानातिविध्यन्ति सर्वे तन्मे तन्वन्त्रायतां सर्वतो बृहदायुष्मान् जरदश्चर्यथानि आमा आरक्षद्देवमणिर्मच्च आरिष्टदातये इमं मेदिमाभिसंवीशद्धं तनूपानं त्रिवरूठ मोजासे अस्मिन्निन्द्रो निदाधातु नृम्णमिमन्ते वासो अभिसंवीशध्वं दीर्घायुत्वाय शतशारदायुष्मान् जरदश्चर्यथा सात् स्वस्तिदा विसाम्पदर्वृत्रः विमृधोपसि इन्द्रो बध्नोतु ते मणिञ्जीगीवाौ अपाराजितः सोमप अभयङ्करो वृषाः सत्त्वा आरक्षत सर्वतोदिपा नक्तञ्च विश्वताः वाजस्य न प्रासवे मातरं महे मदे दिन्नामवचा सागरामहे यस्यामिदं विश्वं भुवनमाविवे सदस्यान्नो देवस्य विदा धर्मासाविषके विश्वे अद्य मरुतो विश्व ऊते विश्वे भवन्त्वग्नय समिद्धाः विश्वे न देवा अवसागमन्तु विश्वमस्तु द्रवेणं वाजो अस्मे वाजो न सप्त प्रतिशतस्रो वा परावतः वाजो न विश्वेर्देवैर्धनसाता इहावतो वाजो न अद्य प्रसोवादिदानं वाजो देवा ऋतुभिर्कल्पयाति वाजो हिमा सर्वा वीरञ्चकार सर्वा आसा वाजपतिर्भवेयम् वाजः पुरस्तादुदमध्यतो नो वाजो देवान् हविषा वर्धयाति वाजो हिमा सर्वा वीरञ्चकार विश्वा आशा वाजपतिर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषधिभिः सोऽहं वाजज्ञसनयमग्ने पयः पृथिव्यां पय ओषधेषु पयोऽन्तरिक्षे पयोऽधोः पयस्वते प्रदेशस्सन्तो मह्यम् देवस्य त्वा सविदुः प्रासवेश्विनोर्बाहुभ्यां पोष्णहस्ताभ्यां सरस्वत्यै वाचो यन्तर्यन्त्रेणाग्न्या साम्राज्येन विषञ्जामि ऋतधामाग्न्यर्गं धर्मः तस्यौषधयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा सज्ञाहितो विश्वसा मासोर्यो गन्धर्वः तस्य मरे जयोऽप्सरस आयुवो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा सुषुम्न सूर्यरश्मिश्चन्द्रमा गन्धर्वः तस्य नक्षत्राण्यप्सरसो भेकुरयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा ऋषिरो विश्वव्यजावातो गन्धर्वः तस्यापो अप्सरसवोर्जो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वार्ताभ्य स्वाहा भुजस्वपर्णो यज्ञो गन्धर्वः तस्य दक्षिण अप्सरसस्तावा नाम
स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाट्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः तस्य ऋक्सामान्यप्सरस एष्टयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाट्ताभ्यः स्वाहा स नो भुवनस्य पते प्रजापते यस्य त उपरि गृह यस्य देहा अस्मै ब्रह्मणेऽस्मै क्षत्राय महिषर्म यच्छ स्वाहा समुद्रासि नभस्वानार्द्रदाणुशम्भ मायो भोरभिमावाहि स्वाहा मारुतोऽसि मरुताङ्गणशम्भोर्मायो भोरभिमावाहि स्वाहा अवस्योरासि दुवस्वाञ्छम्भोर्मायो भोरभिमावाहि स्वाहा यास्ते अग्ने सौर्ये रुचो दिवा मातन्वन्ते रश्मिभिः ते भर्नो अद्य सर्वाभिरुचे जनायनस्कृधे यावो देवाः सौर्ये रुचो गोष्वश्वेषु यारुचाः इन्द्राग्नेताभ्यः सर्वाभिरुचन्नो धत्त बृहस्पते रुचन्नो देहि ब्राह्मणेषु रुचग्नराजसु नस्कृधे रुचं विश्वेषु शूद्रेषु मयि देहि रुचारुचम् तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेळमानो वरुणेकबोध्युरोसग्न समान आयुः प्रमोषेः स्वर्णघर्म स्वाहा स्वर्णार्क स्वाहा स्वर्णशुक्र स्वाहा स्वर्णज्योति स्वाहा स्वर्णसूर्य स्वाहा अग्नेयो नज्मिषवसा घृतेन दिव्यज्ञसोपर्णं वयसा बृहन्तम् तेन गमेम ब्रध्नस्य विष्टपज्ञस्वरुहान अधिनागामुत्तमम् इमौ ते पक्षा अजरो पततृणो याभ्याग् रक्षाग्स्य बहग्स्यग्ने ताभ्यां पदेम सुकृता मुलोकं यत्र ऋषयो जग्मः प्रथमजाः पुराणाः यन्दुर्दक्षस्येन ऋता बाहिरण्यपक्षस्य कुनो भूरण्यो महान् सधस्थे ध्रुव आनिषत्तो नमस्ते अस्तु मामाहिग्नसेः दिवो मोर्धासे पृथिव्यानाभिरोर्गपामोषदीनाम् विश्वायुः शर्म सप्रधानमस्पथे विश्वस्य मोर्धन्नधितिष्ठसि श्रुतः समुद्रे ते हृदयमप्स्वायो प्रपोधन्तो दधिम्भिन्त दिवस्पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नो वृष्ट्या वा इष्टो यज्ञभृगोभिराशेर्दावसोभिः तस्य न इष्टस्य प्रेतस्य द्रवे नेहागमे अग्नि इष्टो यदा कोहूतत्समसुस्रोद्धृतो वा मनसो वा सम्भृतं चक्षुषो वा
तदा न प्रेत सुकृता मोलोकं यत्र ऋषयो जग्मः प्रथमज पुराणाः एतज्ञासदस्थपरिते ददामि यमामः अच्छेवधि जातवेदः अन्वागन्ता यज्ञपतिर्वो अत्र तज्ञस्म जानीत परमे व्योमन् एतञ्जानाथ परमे व्योमन् देवाः सदस्था विदरूपमस्याम् यदा गच्छात् पथिभद्देवयाने रिष्टापूर्ते कृणवधाविरस्मै उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सज्ञसृजधामयञ्च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदता ताज्ञसवितुर्वरेण्यस्य चित्रामाहं वृणे सुमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेनाज्ञसहस्रधारां वयस महीङ्गाम् विधेमते परमे जन्मन्नग्ने स्तोमे रवारे सधस्थे यस्माद्योने रुधारेता यजेतं प्रत्यहवेज्ञे जुहुरे समिद्धे प्रेद्धा अग्ने देदिः पुरोणोजस्रया शोर्म्यायविष्ठा स्वाग्नेशस्वन्त उपायन्ति वाजाः अग्ने तमद्य अग्ने त्वन्म अन्तम उतत्राता शिवभावावरोध्याः तसोरग्निर्वसो श्रवा अच्छा नक्षेद्यमत्तमग्न रयिन्दाः तन्त्वा तिष्ठदे दिव सुम्नाय नो नमे महे सखिभ्यः वार्त्रहत्याय शवस पृतनाशाह्याय च इन्द्रत्वा वर्तयामसे सहदानम्बुरोहतक्षयन्तामहस्तमिन्द्रसम्पेनः पुणारुम् अभिवृत्रं वर्धमानं पेयारुमपादमिन्द्रतवसा जगन्था विना इन्द्रमृधो जहिनी चायच्छपृतन्यतः यो अस्माभिदा सत्यधरङ्गमयतमाः मृगो न भेमकोचरोगिरिष्ठा पारावत आजगन्धा परस्य सृकज्ञसज्ञसाय पविमिन्द्रतिग्भं विशत्रोहन्ताह्लिविमृधो नुदस्व वैश्वानरो न ऊतय आप्रयाद्वपरावतः अग्निरुग्धे न वाहसा अग्निर्न सोष्ठुते रूपाम् पृष्ठो दिवे पृष्ठो अग्नपृथिव्यां पृष्ठो विश्वा ओषधिराविवेशा वैश्वानरः सहसा पृष्ठो अग्नः स नो दिवासरिषस्पातु नक्तम् अस्यामतं कामामग्ने तपोति अस्यामरयज्ञर इव सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजरजरन्ते देरद्यरे रिमाहि कामामुत्तानहस्तानमसोपसद्य यज्येष्ठे न मनसा यक्षिदेवानश्रेदुता मन्माना विप्रो अग्ने धामच्छदग्निरेन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु न शुभे पुञ्जविष्टदासु षोण्ड्रङ्गप्पाहि शृणुधि गिराः
रक्षोतोकमुतत्मना स्वाद्वेन्तो अस्वादुना देव्रान् देव्रेणामृतामृतेन मधोमते मधोमतादृजामे सग्ने सोमेन सोमो अस्यश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्व राय सूत्राग्ने पच्चस्व नंदाय त्वामहसे त्वा तेजो तेजो मये देहि वीर्यमसि वीर्यं मये देहि बलमसि बलं मये देह्योजोऽस्योजो मये देहि मन्योरासि मन्यं मये देहि सहोऽसि सहो मये देहि याघ्रं विशोचको भौर्गं च रक्षते शेनं पातत्रिनग्नसिंहग्नसेमं पात्वग्नहासः यदा पिपेषा मातरं पुत्रः प्रमोदितोऽधयम् एतत्तदग्न अनृणो भवाम्यहतौ पितरौ मयो सम्प्रजस्थसम्मा भद्रेण वृन्दा विप्रजस्थविमा पापेन वृन्दा श्रेयो वसीय आयत् सम्भूतं भूतं चित्रकेतु प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्वानाथमग्रस्तपन्नमितपन्न रोजमानः शोभमानः कल्याणः
विप्रतस्थसम्माः भद्रेण वृन्दा विप्रतस्थविमा पापेन वृन्दा देवान् यज्ञमादम्बत भेषजं भिषजाश्विना वाचा सरस्वतेऽभिषगिन्द्रायेन्द्रियाणि दधातः दीक्षाये रूपज्ञ षष्पाणि प्रायणे यस्य तोक्माने रयस्य रूपज्ञ सोमस्य लाजा सोमाज्ञ शवो मधु आदित्यरूपं मासरं महावीरस्य नग्नहोः रूपमुपसदा मे तत्तिस्रो रात्रिस्वरासोत सोमस्य रूपं क्रेतस्य परेष्वत्परेषिच्यते अश्वेभ्यां दुग्धं भेषजमिन्द्रायेन्द्रज्ञ सरस्वत्या आसन्दे रूपज्ञ राजासन्दे वेद्ये कुम्भे सोराधाने अन्तार उत्तर वेद्यारूपङ्गारोतरोऽभिषक् वेद्या वेदे समाप्यते बर्हिषा बर्हिरिन्द्रियम् योपेन योपाप्यते प्रणेत अग्निरग्निना हविर्धानं यदश्विनाग्नेऽध्रं यत्सरस्वती इन्द्रायेन्द्रज्ञ सदस्कृतं पत्नीशालङ्गार्हपत्यः प्रेषभ्यप्रेषाणाप्नोत्याप्रेभिराप्रेर्यज्ञस्य प्रयाजभिरनुयाजान् वाषत्कारेभिराहुतेः पशुभिः पशूनाप्नोति पुरोल्लासेर्हवेज्ञस्य छन्दोभिः सामिधेनेर्यजाभिर्वषट्कारान् धानाकारम्भः सक्तावः परे वापः पयोदधे सोमस्य रूपज्ञ हविष आमिक्षावाजेनं मधु दानानाग्रूपं बदरङ्गोपवाकाकरम्भस्य पयसो रूपं यद्यवादध्नो रूपं कर्कन्धोने सोमस्य रूपं वाजेनग्न सौम्यस्य रूपमामिक्षा आश्रावयतस्तोत्र्या अप्रत्याश्रावो अनरूपः यजते धायारूपं प्रागधाय यजामः अर्धर्चैरुग्धानाग्रूपं पदैराप्नोति निविदाः प्रणवे शस्त्रानाग्रूपं पयसा सोम आप्यते ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ
వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ